ॐ श्री अघोराष्टकम्। कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्ताङ्घ्रिकमलघोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम्। विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्चुलकं प्राज्यान्वृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम्। स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। श्री अघोराष्टकम्। ॐ श्री अघोराष्टकम्। कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम्। धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम्।
विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्चुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभृत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्राभयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्चुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्दे भीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम्
श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्ताङ्घ्रिकमलघोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्चुलकं प्राज्यान्वृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितग्रहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम्
विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभृत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्राभयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रिय
श्रीयघोराष्टकम् श्रीयघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्ताङ्घ्रिकमलघोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्चुलकं प्राज्यान्वृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितग्रहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रीयघोराष्टकम् श्रीयघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम्
विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभृत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्राभयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रिय
श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्ताङ्घ्रिकमलघोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्चुलकं प्राज्यान्वृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् जङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम्
विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभृत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्राभयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेऽङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रिय
श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्ताङ्घ्रिकमलघोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्वृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तैङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम्
विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलं वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्राभयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम्
श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्ताङ्घ्रिकमलघोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलं वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्वृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलं वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम्
विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम् श्रियघोराष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलं करे घण्टाखेटकपालशूलकयुतं वामस्थिते बिभ्रतं वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलं वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाशाने क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्राभयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्छुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम्
श्रियघोरष्टकम् श्री अघोरष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्ताङ्घ्रिकमलघोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाषाणे क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम् विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्चुलकं प्राज्यान्वृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषो भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोरष्टकम् श्री अघोरष्टकम् कालाभ्रोत्पलकालगात्रमनलज्वालोर्ध्वकेशोज्ज्वलम् दंष्ट्राद्यस्फुटदोष्ठबिम्बमनलज्वालोग्रनेत्रत्रयम् रक्ताकुरकरक्तमाल्यरचितं रक्तानुलेपप्रियम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् सङ्घालम्बितकिङ्किणिमणिगणप्रालम्बीमालार्चितं डमरुं पिशाचमनिशं शूलं च मूलङ्करै घण्टाखेटकपालशूलकयुतं वामस्थिते बिभृतं वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् नागेन्द्रावृतमूर्धजस्थितगलश्रीहस्तपादाम्बुजम् श्रीमद्दोहकटिकुक्षिपार्श्वमभितो नागोपवीतावृतम् लुतावृश्चिकराजराजितमहाराङ्कितोरस्थलम् वन्देभीष्टफलाप्तयङ्घ्रिकमले घोरास्त्रमन्त्रेश्वरम् धृत्वा पाशुपतास्त्रनाम कृपया यत्कुण्डलिप्राणिनां पाषाणे क्षुरिकास्त्रपाशदलितग्रन्थिं शिवास्त्रावयम्
विघ्नाकाङ्क्षिपदं प्रसादनिरतं सर्वापदां तारकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् घोराघोरतराननं स्फुटदृशं सम्प्रस्फुरच्चुलकं प्राज्यान्नृत्तस्वरूपकं चटचज्ज्वालाग्नितेजककचम् प्रचटत्कृतास्त्रगृण्डमालान्वितम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् भक्तानिष्टकदुष्टसर्पदुरितप्रध्वंसनोद्योगयुक् हस्ताग्रं फणिबद्धहस्तचरणं प्रारब्धयात्रापरम् स्वावृत्त्या स्थितभीषणाङ्कनिकरप्रारब्धसौभाग्यकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यन्मन्त्राक्षरलाज्जितापघनवन्मर्त्याश्च वज्रार्चिषु भूतप्रेतपिशाचराक्षसकला निर्घातपाता इव उत्सन्नाश्च भवन्ति सर्वदुरितप्रोच्चाटनोत्पादकम् वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् यद्ध्यानो ध्रुवपुरुषोषितगृहग्रामस्थिरास्थायिनो भूतप्रेतपिशाचराक्षसप्रतिहता निर्घातपाता इव यद्रूपं विधिना स्मरन् हि विजयी शत्रुक्षयं प्राप्नुते वन्देभीष्टफलाप्तयेन्द्रिकमले घोरास्त्रमन्त्रेश्वरम् श्रियघोराष्टकम्